क्षीरोद्वन्वत्प्रदेशशुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरभद्रैरुपविरजितमुक्तपीयूषवर्षैः आनन्दनीयपुनीयदरिनलिनगदाशङ्खपाणिर्मुकुन्दः भूपादौ यश्वनाभिर्यजसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोध्यो मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगघो भोगिगन्धर्वदैत्ये चित्रं रम्यते तं त्रिभुवनमिशं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभवहरं सर्वलोकैकनाथं। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ओम नमो प्रभविष्णवे। వెంకటరమణ గోవిందా వెంకటరమణ గోవిందా।